इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका मुदिता वित्तालः। प्रधानमन्त्री नरेन्द्र मोदी अद्य प्रधानमन्त्री नागर आवास योजनान्तर्गतं लाइट हाउस प्रोजेक्ट इति आवास परियोजनायाः आधारशिलां स्थापयिष्यति। प्रधानमन्त्रिणा नरेन्द्र मोदिना कोविड संक्रमणं पराजेतुं नूतन वर्षे दवाई भी कड़ाई भी इत्याख्यं नूतनं मन्त्रं राष्ट्रवासिभ्यः प्रदत्तम्। देशे कोविड 19 महामार्याः सूच्यौषध परीक्षणाय अद्य अभ्यास परीक्षणं राज्य चतुष्टये प्रारप्स्यते। अपि च देशे राष्ट्रिय राजमार्ग स्थितेषु यातायात कर संग्रह केन्द्रेषु अद्य आरभ्य फास्टैग इति वाहन यात्रानुमति पत्रस्य नूतन व्यवस्था प्रारप्स्यते। राष्ट्रपति उपराष्ट्रपतिभ्यां देशवासिभ्यः एकविंशति उत्तर 2000तमस्य ख्रीस्ताब्दस्य शुभकामनाः प्रदत्ताः। निज सन्देशे राष्ट्रपतिः रामनाथ कोविन्दः प्रावोचत् यत् प्रत्येकं नववर्षं अस्मभ्यं नूतनावसरं प्रददाति, येन वयं वैयक्तिक सामाजिक विकासाय च प्रयतमानो भविष्यामः। सम्प्रति च कोविड संक्रमणं पराजेतुं अस्माभिः सम्भूय कार्यं कर्तव्यम्। उपराष्ट्रपतिः एम वेंकैया नायडू प्रावोचत् यत् नववर्षावसरे नवस्फूर्तिना साकं नूतन आशा अस्मान् प्रेरयिष्यति। प्रधानमन्त्री नरेन्द्र मोदी अद्य वीडियो कॉन्फ्रेंसिंग इति दृश्य श्रव्य माध्यमेन प्रधानमन्त्री नागर आवास परियोजनायाः आधारशिलां स्थापयिष्यति। अत्रावसरे श्रीमोदी नवरीतिः इति नवनिर्माण प्रौद्योगिकीं सम्बद्धस्य प्रमाणपत्रीय पाठ्यक्रमस्य शुभारम्भम् अपि करिष्यति। गुजरात, त्रिपुरा, उत्तरप्रदेश, झारखण्ड, मध्यप्रदेश, तमिलनाडु, आन्ध्रप्रदेशानां मुख्यमन्त्रिणः, नागर आवास मन्त्री च अत्रावसरे उपस्थिताः भविष्यन्ति। कोविड 19 संक्रमणं विरुध्य भारते स्वास्थ्यलाभ स्थिति भद्रतामेति। स्वास्थ्यलाभ मिति अधुना 96.04% संवृत्ता। विगते अहोरात्रे एकविंशत्युत्तर 800,000+ जना आरोग्यं प्राप्तवन्त। स्वास्थ्य मन्त्रालयानुसारेण इदानीं सक्रिय प्रकरणानां संख्या 650,000+ वर्तते। प्रधानमन्त्रिणा नरेन्द्र मोदिना गतदिने दृश्य श्रव्यांकन माध्यमेन गुजरातस्य राजकोट नगरे अखिल भारतीय आयुर्विज्ञान संस्थानस्य आधारशिला स्थापिता। अवसरेऽस्मिन् प्रधानमन्त्रिणा निगदितं यत् निवर्तमानोऽयं वर्षं स्वास्थ्य संकटैः परिपूर्णमासीत्, एकविंशत्यधिक 2000तमं वर्षं च समाधानस्य भविष्यति। तेनोक्तं यत् अनेन प्रशासनेन स्वास्थ्यक्षेत्रे समग्रदृष्ट्या कार्यं कृतम्, निवारक उपायैः सह आधुनिकं सौविध्यम् अपि प्रारब्धम्, अपि च राष्ट्रं पूर्णसन्नद्धतया सूच्यौषध प्रदानाय तत्परं विद्यते। देशे कोविड 19 महामार्याः सूच्यौषध प्रदानाय अभ्यास परीक्षणानि श्वः प्रारप्स्यन्ते। केन्द्र प्रशासनेन राज्यानि केन्द्र प्रशासित प्रदेशाश्च सूच्यौषध दानाय सुनिश्चितां व्यवस्थां कर्तुं समादिष्टाः। केन्द्रीय माध्यमिक शिक्षाभिकरणेन दशम द्वादश कक्षयोः बोर्ड परीक्षायाः आयोजनं मे मासस्य चतुर्थ दिनात् प्रारप्स्यते। शिक्षामन्त्री रमेश पोखरियाल निशंकः गतसायंकाले 6 वादने दशमी द्वादशी कक्षयोः सीबीएसई बोर्ड परीक्षायाः तिथेः घोषणाम् अकरोत् इति वार्ताः।